హరి ఓం శ్రీమన్నారాయణీయము డెబ్భై నాలుగవ దశకము మధురాపురిలో శ్రీకృష్ణుని లీలా విలాసములు సంప్రాప్ తత్రాంతరస్మిన్ వసన్ सम्प्राप्तो मधुरां दिनार्धविगमे तरस्मिन् वसन् आरामे मे विहितासनः सखि जनैर्यातः पुरीमीक्षितुम् आरा मे विहितासनस्सखि जनैर्यातः पुरीमीक्षितुं प्रापो राजपथं चिरश्रुतिधृत व्यालोक प्रापो राजपथं चिरस्रुतिधृत व्यालोक कौतूहलस्त्री पुंसोद्यदगण्यपुण्यनिगळैराकृष्यमाणोनुकिं कौतूहलस्त्रीपुंसोद्यदगण्यपुण्यनिगळैराकृष्यमाणोनुकिम् सम्प्राप्तो मधुरादिनाथ विगमे तत्रान्तरस्मिन् वसन् आरामे मे विहितासनस्सखि जनैर्यातः पुरी प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यदगण्यपुण्यनिगळैराकृष्यमाणो नु किं त्वत्पादद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः त्वत्पादद्युतिवत्स सम्प्राप्ता विलसत्पयोधररुचो पयोधररुचो लोला भवदृष्टिवत् सम्प्राप्ता विलसत्पयोधररुचो पयोधररुचो लीला भवद् दृष्टिवत् स्थलीवदयिते मन्दस्मिता हारिण्यस्त्वदुरः स्थलीवदयिते मन्दस्मिता प्रौढिवन् नैर्मल्यो लसिताः प्रौढिवन्नैर्मल्यो लसिताः कचौघरुचिवद्राजत्कलापाश्रिताः त्वत्पादद्युतिवत्स रागसुभगास्त्वन्मूर्तिवद्योषितः सम्प्राप्ता लोलाभवदृष्टिवत् हारिण्यस्त्वदुरः स्थली वदयिते मन्दस्मितप्रौढिवन् नैर्मल्योल्लसिताः कचौ तासामाकलयन्नपाङ्गवलनैर्मोदम् लयन्नपाङ्गवलनैर्मोदम् प्रहर्षाद्भुतव्यालोलेषु जनेषु प्रहर्षाद्भुतव्या लोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं या, या हि कस्ते कस्ते दास्यति राजकीयवसनं या याहिति ते सद्यस्तस्य करेण शीर्षमहृता सोप्यापपुण्यां गतिं सद्यस्तस्य करेण शीर्षमहृत सोपा सोपाप्यापपुण्यां गतिम् सामाकलयन्नपाङ्गवलनैर्मोदम् प्रहसाद्भुत य लोलेषु जनेषु तत्र रजकम् कञ्चित् पटीम् प्रार्थयन् कस्ते दास्यति राजकीयवसनम् या हि सद्यस्तस्य करेण शीर्षमहृता सोऽप्यापपुण्यां गतिं भूयोवायकमेकमायतमतिं तोषेण वेशोचितम् भूयोवायकमेकमायतमितं तोषेण वेशोचितं दास्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनां दास्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनां मालाभिस्तबकैस्तवैरपि पुनर्माला कृता मानि मालाभिः स्तबकहैस्तवरैः पुनर्माला कृता भक्तिं तेन वृतां दिदेसिथ परां लक्ष्मीं च लक्ष्मीपते भक्तिं तेन वृतां दिदेसिथ परां लक्ष्मीं च लक्ष्मीपते भूयोन् यकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद मालाभिस्तबकैलवैरपि पुनर्माला कृतामानितो भक्तिं ते न वृतां विदेशिथ परं च लक्ष्मीपते कुब्जा मब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्य महान्तं हृदि दत्ते साधु किलाङ्गरागमददस्ता हृदि चित्तस्थामृजुता मध प्रथयितुं गात्रेऽपि स्फुटं चित्तस्तामृजुतामथ प्रथयितुं गात्रेऽपि तस्य स्फुटं गृह्णन्मञ्जूकरेण तामुदनयस्तावज्जगत्सुन्दरी गृह्णान्मञ्जूकरेण तामुदनयस्तावज्जगत्सुन्दरी जगत्सुन्दरी जगत्सुन्दरी कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्या महान्तं हृदि ितस्तामृजुतामथ प्रथयितुं गात्रेऽपि मञ्जुकरेण गृह्णन्मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव वा विभो नात्यन्तपा जनाः तावन्निश्चितवैभवास्तव वा विभो नात्यन्तपा जनाः यत्किञ्चिद् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं यत्किञ्चिद् ददति स्म शक्त्यनुसुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबद्धाञ्जलिः गृह्णानः कुसुमादि किञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठं बतः यतो विपुला मार्तिं व्रजामि प्रभो नातिष्ठं बतः यतो ज्यविपुला मार्तिं प्रजामि प्रभो तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः स्म ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः नातिष्ठम्बतः यतो ज्यविपुलामार्तिं व्रजामि प्रभो येष्यामीति विमुक्तयापि भगवन्नाले पदात्रयातया विमुक्तयापि भगवन्नाले पदात्रियातया दूरात्कातरया निरीक्षितगतिस्त्वम् प्राविशो गोपुरं निरीक्षत निरीक्षतगतिस्त्वं प्राविशो गोपुरम् आघोषानुमित त्वदागम महाहर्षोल्लद्देवकी आघोषानुमित त्वदागम महा षो महाहर्षोल्लदेवकी महाहर्षो वक्षोज वक्षोजप्रगलत् पयोरसमिषात् त्वत्कीर्तिरन्तर्गता वक्षोजप्रगल्प प्रगलत् पयोरसमिषात् त्वत्कीर्तिरन्तर्गता येष्यामीति विमुक्तयापि भगवन्नालेपदात्र्यातया दूरात्पातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमित त्वदागम महाहर्षोल्लत् देवकी वक्षोज जगलत् पयोरसमिषात्कीर्तिरन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण ननु तेजसा पुरुषैर्दूरेण दत्तान्तरः माधुर्येण नु तेजसा नु पुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः सृग्भिर्भूषितमर्चितं वरधन् वरधन् धनु धनुः वरधनुर्मामेति वरधनुर्मामेति वादात्पुरः प्रागृह्णा समरोपयः किल समाक्राक्षीरभां क्षीरपि प्रागृह्णा समरोपयः किल समाक्राक्षीरभां क्षीरपि आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण रतान्तरः स्रग्भिर्भूषितमर्चितं परधनुर्मामेति वादात्पुरः प्रागृणा समरोपयः किल समाक्रा क्षीरभां क्षीरपि स्वः कं पुरतः प्रारम्भतुर्योपमः स्वः कं पक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः चापध्वंसमःध्वनिस्तव विभो देवानरोमां चयत् चपध्वंसमःध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपधुस्तदुदितः कोदण्डखण्डद्वयी कंसस्यापि च वेपधु दुदितः कोदण्डखण्डद्वयी चण्डाभ्याहत रक्षिपूरुषरवैरुत्कूलितोऽभू भूत्वया। चण्डाभ्याहत रक्षि पूर शर वैक्षि रक्षिपूरुष रक्षिपूरुष वैरवैरुत्कूलितो भूत्वया रवैरुत्कूलितो भूत्वया स्वः कं सक्षपणोत्सवस्य पुरतः प्रारम्भतुर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरो माञ्जयत् कंसस्यापि च वे कोदण्डखण्डद्वयी चण्डाभ्याहतरक्षि भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वन् प्रस्वपन् प्रस्वपन् आनन्दन् नवतार कार्यघटनाद् वातेष संरक्ष माम् आनन्दन् नवतार कार्यघटनात् न संरक्ष माम् शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदम् प्रविचरन् सायं गतो वाटिकाम् श्रीदाम्ना सह राधिका विरहजम् खेदं वदन् प्रस्वपन् आनन्दन्नवतार कार्यघटनाद् वाते स संरक्षमा इति श्रीकृष्णस्य मधुरापुर्यां लीलाविलास नाम चतुस्सप्ततितमदशकं डभै नालको दशकम् नारायण नारायण गोविन्द श्रीमन्नारायण नारायण नारा गोविन्द ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಓಂ